श्रुतिस्मृतिपुराणानाम् आलयम् करुणालयम् नमामि भगवत्पादम् शङ्करम् लोकशङ्करम्। नमस्तस्मै भगवते शङ्कराचार्यरूपिणे येन वेदान्तविद्येयम् उद्धृता वेदसागरात्। शिवशक्त्या युक्ता यदि भवति शक्तः प्रभवितुम् न चेदेवम् देवो न खलु कुशलः स्पन्दितुमपि। अतस्त्वामाराध्याम् हरिहरविरिञ्चादिभिरपि प्रणन्तुम् स्तोतुम् वा कथमकृतपुण्यः प्रभवति। तनीयाम् सम्पांसुम् तव चरणपङ्केरुहभवम् विरिञ्चिः सञ्चिन्वन् विरचयति लोकानविकलम्। वहत्येनम् शौरिः कथमपि सहस्रेण शिरसाम् हरः संक्षुभ्यैनम् भजति भसितोद्धूलनविधिम्। अविद्यानामन्तस्तिमिरमिहिरद्वीपनगरी जडानाम् चैतन्यस्तबकमकरन्दश्रुतिझरी। दरिद्राणाम् चिन्तामणिगुणनिका जन्मजलधौ निमग्नानाम् दंष्ट्रा मुररिपुवराहस्य भवति। त्वदन्यः पाणिभ्याम् अभयवरदो दैवतगणः त्वमेका नैवासि प्रकटितवराभीत्यभिनया। भयात्त्रातुम् दातुम् फलमपि च वाञ्छासमधिकम् शरण्ये लोकानाम् तव हि चरणावेव निपुणौ। हरिस्त्वामाराध्य प्रणतजनसौभाग्यजननीम् पुरानारी भूत्वा पुररिपुमपि क्षोभमनयत्। स्मरोऽपि त्वाम् नत्वा रतिनयनलेह्येन वपुषा मुनीनामप्यन्तः प्रभवति हि मोहाय महताम्। धनुः पौष्पम् मौर्वी मधुकरमयी पञ्चविशिखाः वसन्तः सामन्तो मलयमरुदायोधनरथः। तथाप्येकः सर्वम् हिमगिरिसुते कामपि कृपाम् अपाङ्गात्ते लब्ध्वा जगदिदमनङ्गो विजयते। क्वणत्काञ्चीदामा करिकलभकुम्भस्तननता परिक्षीणा मध्ये परिणतशरच्चन्द्रवदना। धनुर्बाणान् पाशम् सृणिमपि दधाना करतलैः पुरस्तादास्ताम्नः पुरमथितुराहो पुरुषिका। सुधासिन्धोर्मध्ये सुरविटपि वाटे परिवृते मणिद्वीपे नीपोपवनवति चिन्तामणिगृहे। शिवाकारे मञ्चे परमशिवपर्यङ्कनिलयाम् भजन्ति त्वाम् धन्याः कतिचन चिदानन्दलहरीम्। महीम् मूलाधारे कमपि मणिपूरे हुतवहम् स्थितम् स्वाधिष्ठाने हृदि मरुतमाकाशमुपरि। मनोऽपि भ्रूमध्ये सकलमपि भित्त्वा कुलपथम् सहस्रारे पद्मे सहरहसि पत्या विहरसे। सुधाधारासारैः चरणयुगलान्तर्विगलितैः प्रपञ्चम् सिञ्चन्ति
पुनरपि रसाम्नाय महसः अवाप्य स्वाम् भूमिम् भुजगनिभमध्युष्टवलयम् स्वमात्मानम् कृत्वा स्वपिशिकुलकुण्डे कुहरिणि चतुर्भिः श्रीकण्ठैः शिवयुवतिभिः पञ्चभिरपि प्रभिन्नाभिः शम्भोः नवभिरपि मूलप्रकृतिभिः चतुश्चत्वारिंशत् वसुदलकलाश्रत्रिवलयत्रिरेखाभिः सार्धम् तव शरणकोणाः परिणताः त्वदीयम् सौन्दर्यम् तुहिनगिरिकन्ये तुलयितुम् कवीन्द्राः कल्पन्ते कथमपि विरिञ्चि प्रभृतयः यदा लोकौत्सुक्यात् अमरललनायान्ति मनसा तपोभिर्दुष्प्रापाम् अपि गिरिशसायुज्य पदवीम् नरम् वर्षीयांसम् नयनविरसम् नर्मसु जडम् तवापाङ्गालोके पतितमनुधावन्ति शतशः गलद्वेणीबन्धाः कुचकलशविस्रस्तसिचयाः हठात्त्रुट्यत्काञ्चो विगलितदुकूला युवतयः क्षितौ 150 द्विसमधिकपञ्चाशदुदके हुताशे 62 चतुरधिकपञ्चाशदनिले दिवि 230 मनसि च 64 ये मयूखास्तेषामप्युपरि तव पादाम्बुजयुगम् शरज्योत्स्नाशुद्धाम् शशियुतजटाजोटमकुटाम् वरत्रासत्राणस्फटिकघटिका पुस्तककराम् सकृन्नत्वा नत्वा कथमिव सताम् सन्निदधते मधुक्षीरद्राक्षा मधुरिमधुरीणाः फणितयः कवीन्द्राणाम् चेतः कमलवनबालातपरुचिम् भजन्ते ये सन्तः कतिचिदरुणामेव भवतीम् विरिञ्चि प्रेयस्याः तरुणतरशृङ्गारलहरी गभीराभिर्वाग्भिः विदधति सताम् रञ्जनममी सवित्रीभिर्वाचाम् शशिमणिशिलाभङ्गरुचिभिः वशिन्याद्याभिस्त्वाम् सह जननि सञ्चिन्तयति यः सकर्ता काव्यानाम् भवति महताम् भङ्गिरुचिभिः वचोभिर्वाग्देवी वदनकमलामोदमधुरैः तनुच्छायाभिस्ते तरुणतरणिः श्रीसरणिभिः दिवम् सर्वामुर्वीम् अरुणिमनिमग्नाम् स्मरति यः भवन्त्यस्य द्वनहरिणशालेन नयनाः सहोर्वश्यावश्याः कति न गीर्वाणगणिकाः मुखम् बिन्दुम् कृत्वा कुचयुगमधस्तस्य तदधो हरार्धम् ध्यायेद्यो हरमहिषि ते मन्मथकलाम् ससद्यः सङ्क्षोभम् नयति वनिता इत्यतिलघु त्रिलोकीमप्याशु भ्रमयति रवीन्दुस्तनयुगाम् किरन्तीम् अङ्गेभ्यः किरणनिकुरुम्बामृतरसम् हृदि त्वामाधत्ते हिमकरशिलामूर्तिमिव यः ससर्पाणाम् दर्पम् शमयति शकुन्ताधिप इव ज्वरप्लुष्टान् दृष्ट्या
सुखयति सुधाधारसिरया तटिल्लेखा तन्वीम् तपनशशिवैश्वानरमयीम् निषण्णाम् षण्णामप्युपरि कमलानाम् तव कलाम् महापद्माटव्याम् मृदितमलमायेन मनसा महान्तः पश्यन्तो दधति परमाह्लादलहरीम् भवानि त्वम् दासे मयि वितरदृष्टिम् सकरुणाम् इति स्तोतुम् वाञ्छन् कथयति भवानि त्वमिति यः तदैव त्वम् तस्मै दिशसि निजसायुज्य पदवीम् मुकुन्द ब्रह्मेन्द्रस्फुटमकुटनीराजितपदाम् त्वया हृत्वा वामम् वपुरपरितृप्तेन मनसा शरीरार्धम् शम्भोः अपरमपि शङ्के हृतमभूत् यदेतत्त्वद्रूपम् सकलमरुणाभम् त्रिनयनम् कुचाभ्यामानम्रम् कुटिलशशिचूडालमकुटम् जगत्सूते धाता हरिरवति रुद्रः क्षपयते तिरस्कुर्वन्नेतत् स्वमपि वपुरीशस्तिरयति सदा पूर्वः सर्वम् तदिदमनुगृह्णाति च शिवः तवाज्ञामालम्ब्य क्षणचलितयोर्भ्रूलतिकयोः त्रयाणाम् देवानाम् त्रिगुणजनितानाम् तव शिवे भवेत्पूजा पूजा तव चरणयोर्या विरचिता तथा हि त्वत्पादोद्वहनमणिपीठस्य निकटे स्थिता ह्येते शश्वत् मुकुलितकरोत्तंसमकुटाः विरिञ्चिः पञ्चत्वम् व्रजति हरिराप्नोति विरतिम् विनाशम् कीनाशो भजति धनदो याति निधनम् वितन्द्री माहेन्द्रे विततिरपि सम्मीलितदृशा महासंहारेऽस्मिन् विहरति सति त्वत्पतिरसौ जपो जल्पः शिल्पम् सकलमपि मुद्राविरचना गतिः प्रादक्षिण्यक्रमणमशनाद्याहुतिविधिः प्रणामः संवेशः सुखमखिलमात्मार्पणदृशा सपर्यापर्यायः तव भवतु यन्मे विलसितम् सुधामप्यास्वाद्य प्रतिभयजरामृत्युहरिणीम् विपद्यन्ते विश्वे विधिशतमखाद्यादिविशदः करालम् यत्क्ष्वेलम् कबलितवतः कालकलना न शम्भोस्तन्मूलम् तव जननि ताटङ्कमहिमा किरीटम् वैरिञ्चम् परिहर पुरः कैटभभिदः कठोरे कोटीरे स्खलसि जहि जम्भारिमकुटम् प्रणम्रे श्वेतेषु प्रसभमुपयातस्य भवनम् भवस्याभ्युत्थाने तव परिजनोक्तिर्विजयते स्वदेहोद्भूताभिः घृणिभिरणिमाद्याभिरभितो निषेव्ये नित्ये त्वाम् अहमिति सदा भावयति यः किमाश्चर्यम् तस्य त्रिनयनसमृद्धिम् तृणयतो महासम्मर्ताग्निः विरचयति नीराजनविधिम् चतुष्षष्ट्या तन्त्रैः सकलमभिसन्धाय भुवनम्
स्थितस्तत्तत्सिद्धिप्रसवपरतन्त्रैः पशुपतिः पुनस्त्वन्निर्बन्धात् अखिलपुरुषार्थैकघटना स्वतन्त्रम् ते तन्त्रम् क्षितितलमवातीतरदिदम् शिवः शक्तिः कामः क्षितिरथ रविः शीतकिरणः स्मरोऽहंसः शक्रः तदनु च परामारहरयः अमीहृल्लेखाभिः तिसृभिरवसानेषु घटिताः भजन्ते वर्णास्ते तव जननि नामावयवताम् स्मरम् योनिम् लक्ष्मीम् तृतयमिदमादौ तव मनोः निधायैके नित्ये निरवधि महाभोगरसिकाः भजन्ति त्वाम् चिन्तामणिगुणनिबद्धाक्षवलयाः शिवाग्नौ जुह्वन्तः सुरभिघृतधाराहुतिशतैः शरीरम् त्वम् शम्भोः शशिमिहिरवक्षोरुहयुगम् तवात्मानम् मन्ये भगवति नवात्मानमनघम् अतः शेषशेषीत्ययमुभयसाधारणतया स्थितः सम्बन्धो वाम् समरसपरानन्दपरयोः मनस्त्वम् व्योमत्वम् मरुदसि मरुत्सारथिरसि त्वमापस्त्वम् भूमिः त्वयि परिणतायाम् न हि परम् त्वमेव स्वात्मानम् परिणमयितुम् विश्ववपुषा चिदानन्दाकारम् शिवयुवतिभावेन बिभृशे तवाज्ञाचक्रस्थम् तपनशशिकोटिद्युतिधरम् परम् शम्भुम् वन्दे परिमिलितपार्श्वम् परचिता यमाराध्यन् भक्त्या रविशशिशुचीनाम विषये निरालोके लोके निवसति हि भालोकभुवने विशुद्धौ ते शुद्धस्फटिकविशदम् व्योमजनकम् शिवम् सेवे देवीम् अपि शिवसमानौ व्यवसिताम् ययोः कान्त्या यान्त्याः शशिकिरणसारूप्यसरणेः विधूतान्तर्ध्वान्ता विलसति चकोरीव जगति समुन्मीलत्संवित्कमलमकरन्दैकरसिकम् भजेऽहम् सद्वन्द्वम् किमपि महताम् मानसचरम् यदालापादष्टादशगुणितविद्यापरिणतिः यदा दत्ते दोषात् गुणमखिलमद्भ्यः पय इव तव स्वाधिष्ठाने हुतवहमधिष्ठाय निरतम् तमीडे संवर्तम् जननि महतीम् ताम् च समयाम् यदा लोके लोकान् दहति महति क्रोधकलिते दयार्द्राया दृष्टिः शिशिरमुपचारम् रचयति तटित्वम् त्वम् शक्त्या तिमिरपरिपन्थिः स्फुरणया स्फुरन्नानारत्नाभरणपरिणद्धेन्द्रधनुषम् तव श्यामम् मेघम् कमपि मणिपूरैकशरणम् निषेवे वर्षन्तम् हरमिहिरतप्तम् त्रिभुवनम् तवाधारे मूले सहसमयया लास्यपरया नवात्मानम् मन्ये नवरसमहाताण्डवनटम् उभाभ्यामेताभ्याम्
उदयविधिमुद्दिश्य दयया सनाथाभ्याम् जज्ञे जनकजननीमज्जगदिदम् गतैर्माणिक्यत्वम् गगनमणिभिः सान्द्रघटितम् किरीटम् ते हैमम् हिमगिरिसुते कीर्तयति यः सनीडे यच्छायाच्छुरणशबलम् चन्द्रशकलम् धनुष्यौनासीरम् किमिति न निबध्नाति धिषणाम् धुनोतु ध्वान्तम् नः तुलितदलितेन्दीवरवनम् घनस्निग्धश्लक्ष्णम् चिकुरनिकुरुम्बम् तव शिवे यदीयम् सौरभ्यम् सहजमुपलब्धुम् सुमनसो वसन्त्यस्मिन्मन्ये बलमथनवाटी विटपिनाम् तनोतु क्षेमम् नः तव वदन सौन्दर्यलहरी परीवाहस्रोतः सरणिरिव सीमन्तसरणिः वहन्ती सिन्दूरम् प्रबलकबरी भारतिमिरद्विषाम् वृन्दैर्बन्दीकृतमिव नवीनार्ककिरणम् अरालैः स्वाभाव्यात् अलिकलभसश्रेभिरलकैः परीतन्ते वक्त्रम् परिहसति पङ्केरुहरुचिम् दरस्मेरे यस्मिन् दशनरुचिकिञ्जल्करुचिरे सुगन्धौ माद्यन्ति स्मरदहनचक्षुर्मधुलिहः ललाटम् लावण्यद्वितिविमलमाभाति तव यत् द्वितीयम् तन्मन्ये मकुटघटितम् चन्द्रशकलम् विपर्यासन्न्यासात् उभयमपि सम्भूय च मिथः सुधालेपस्यूतिः परिणमतिराकाहिमकरः भ्रुवौ भुग्ने किञ्चित् भुवनभयभङ्गव्यसनिनि त्वदीये नेत्राभ्याम् मधुकररुचिभ्याम् धृतगुणम् धनुर्मन्ये सव्येतरकरगृहीतम् रतिपतेः प्रकोष्ठे मुष्टौ च स्थगयति निगूढान्तरमुमे अहः सूते सव्यम् तव नयनमर्कात्मकतया त्र्यामाम् वामन्ते सृजति रजनीनायकतया तृतीया ते दृष्टिः दरदलितहेमाम्बुजरुचिः समाधत्ते सन्ध्याम् दिवसनिशयोरन्तरचरीम् विशाला कल्याणी स्फुटरुचिरयोध्या कुवलयैः कृपाधारा किमपि मधुरा भोगवतिका अवन्ती दृष्टिस्ते बहुनगरविस्तारविजया ध्रुवम् तत्तन्नामव्यवहरणयोग्या विजयते कवीनाम् सन्दर्भस्तबकमकरन्दैकरसिकम् कटाक्षव्याक्षेपभ्रमरकलभौ कर्णयुगलम् अमुञ्चन्तौ दृष्ट्वा तव नवरसास्वादतरलौ असूयासंसर्गात् अलिकनयनम् किञ्चिदरुणम् शिवे शृङ्गारार्द्रा तदितरजने कुत्सनपरा सरोषा गङ्गायाम् गिरिशचरिते विस्मयवती हराहिभ्यो भीता सरसिरुह सौभाग्यजयिनी सखीषु स्मेराते मयि जननि दृष्टिः सकरुणा गते कर्णाभ्यर्णम्
गरुत इव पक्ष्माणि दधति पुराम्भेत्तुश्चित्तप्रशमरसविद्रावणफले इमे नेत्रे गोत्राधरपतिकुलोत्तंसकलिके तवाकर्णाकृष्टस्मरशरविलासम् कलयतः विभक्तत्रैवर्ण्यम् व्यतिकरितलीलाञ्जनतया विभाति त्वन्नेत्रत्रितयमिदमीशानदयिते पुनः स्रष्टुम् देवान् द्रुहिणहरिरुद्रानुपरतान् रजः सत्त्वम् बिभ्रत् तम इति गुणानाम् त्रयमिव पवित्रीकर्तुम् नः पशुपतिपराधीनहृदये दयामित्रैर्नेत्रैः अरुणधवलश्यामरुचिभिः न दस्योणो गङ्गा तपनतनयेति ध्रुवममुम् त्रयाणाम् तीर्थानाम् उपनयसि सम्भेदमनघम् निमेषोन्मेषाभ्याम् प्रलयमुदयम् याति जगति तवेत्याहुः सन्तो धरणिधरराजन्यतनये त्वदुन्मेषाज्जातम् जगदिदमशेषम् प्रलयतः परित्रातुम् शङ्के परिहृतनिमेषास्तव दृशः तवापर्णे कर्णे जपनयनपैशून्यचकिता निलीयन्ते तोये नियतमनिमेषाश्यफरिकाः इयम् च श्रीर्बद्धच्छदपुटकवाटम् कुवलयम् जहाति प्रत्यूषे निशि च विघटय्य प्रविशति दृशाद्राघीयस्या दरदलितनीलोत्पलरुचा दवीयाम् सन्दीनम् स्नपय कृपया मामपि शिवे अनेनायम् धन्यो भवति न च ते हानिरियता वने वा हर्म्ये वा समकरनिपातो हिमकरः अरालन्ते पाले युगलमगराजन्यतनये न केशामाधत्ते कुसुमशरको दण्डकुतुकम् तिरश्चीनो यत्र श्रवणपथमुल्लङ्घ्य विलसन् अपाङ्गव्यासङ्गो दिशति शरसन्धानधिषणाम् स्फुरद्गण्डाभोगप्रतिफलितताटङ्कयुगलम् चतुश्चक्रम् मन्ये तव मुखमिदम् मन्मथरथम् यमारुह्य द्रुह्यत्यवनिरथमर्केन्दुचरणम् महावीरो मारः प्रमथपतये सज्जितवते सरस्वत्या सूक्तेः अमृतलहरे कौशलहरेः पिबन्त्याः शर्वाणि श्रवणचुलुकाभ्यामविरलम् चमत्कारश्लाघाचलितशिरसः कुण्डलगणो झणत्कारैस्तारैः प्रतिवचनमाचष्ट इव ते असौ नासा वंशः तुहिनगिरिवंशध्वजपटि त्वदीयो नेदीयः फलतु फलमस्माकमुचितम् वहत्यन्तर्मुक्तः शिशिरकरनिःश्वासगलितम् समृद्ध्यायत्तासाम् बहिरपि च मुक्तामणिधरः प्रकृत्या रक्तायाः तव सुदति दन्तच्छदरुचेः प्रवक्ष्ये सादृश्यम् जनयतु फलम् विद्रुमलता न बिम्बम् त्वद्बिम्बप्रतिफलनरागादरुणितम् तुलामध्यारोढुम्
कथमिव विलज्जेत कलया स्मितज्योत्स्नाजालम् तव वदनचन्द्रस्य पिबताम् चकोराणामासीत् अतिरसतया चञ्चुजडिमा अतस्ते शीतांशोः अमृतलहरीमाम्लरुचयः पिबन्ति स्वच्छन्दम् निशि निशि भृशम् काञ्जिकधिया अविश्रान्तम् पत्युः गुणगणकथाम्रेडन जपा जपा पुष्पच्छाया तव जननि जिह्वा जयति सा यदग्रासीनायाः स्फटिकदृशदच्छच्छविमयी सरस्वत्या मूर्तिः परिणमति माणिक्यवपुषा रणे जित्वा दैत्यान् अपहृतशिरस्त्रैः कवचिभिः निवृत्तैश्चण्डांशत्रिपुरहर निर्माल्यविमुखैः विशाखेन्द्रोपेन्द्रैः शशिविशदकर्पूरशकला विलीयन्ते मातः तव वदनताम्बूलकबलाः विपञ्च्या गायन्ते विविधमपदानम् पशुपतेः त्वयारब्धे वक्तुम् चलितशिरसा साधुवचने तदीयैर्माधुर्यैः अपलपिततन्त्रे कलरवाम् निजाम् वीणाम् वाणी निचुलयति चोलेन निभृतम् कराग्रेण स्पृष्टम् तुहिनगिरिणा वत्सलतया गिरीशेनोदस्तम् मुहुरधरपानाकुलतया करग्राह्यम् शम्भोः मुखमुकुरवृन्तम् गिरिसुते कथम् कारम् ब्रूमः तव चुबुकमौपम्यरहितम् भुजाश्लेषान्नित्यम् पुरदमयितुः कण्टकवती तव ग्रीवाधत्ते मुखकमलनालश्रियमियम् स्वतः श्वेता कालागरुबहुलजम्बालमलिना मृणालीलालित्यम् वहति यदधोहारलतिका गले रेखास्तिस्र गतिगमकगीतैकनिपुणे विवाहव्यानद्ध प्रगुणगुणसङ्ख्याप्रतिभुवः विराजन्ते नानाविधमधुररागाकरभुवाम् त्रयाणाम् ग्रामाणाम् स्थितिनियमसीमान इव ते मृणाली मृद्वीनाम् तव भुजलतानाम् चतसृणाम् चतुर्भिः सौन्दर्यम् सरसिज भवस्तौति वदनैः नखेभ्यः सन्त्रस्यन् प्रथममथनादन्धकरिपोः चतुर्णाम् शीर्षाणाम् सममभयहस्तार्पणधिया नखानाम् उद्योतैः नवनलिनरागम् विहसताम् कराणाम् ते कान्तिम् कथय कथयामः कथमुमे कयाचिद्वा साम्यम् भजतु कलया हन्तकमलम् यदि क्रीडल्लक्ष्मी चरणतललाक्षारसचणम् समम् देवि स्कन्दद्विपवदनपीतम् स्तनयुगम् तवेदम् नः खेदम् हरतु सततम् प्रस्नुतमुखम् यदालोक्याशङ्काकुलितहृदयो हासजनकः स्वकुम्भौ हेरम्बः परिमृशति हस्तेन झटिति अमूते वक्षोजौ अमृतरसमाणिक्यकुतुपौ न सन्देहस्पन्दो
नगपति पताके मनसि नः पिबन्तौ तौ यस्मात् अविदितवधू सङ्गरसिकौ कुमारावद्यापि द्विरदवदनक्रौञ्चदलनौ वहत्यम्बस्तम्बे रमदनुजकुम्भप्रकृतिभिः समारब्धाम् मुक्तामणिभिरमलाम् हारलतिकाम् कुचाभोगो बिम्बाधररुचिभिरन्तः शबलिताम् प्रतापव्यामिश्राम् पुरदमयितुः कीर्तिमिव ते तव स्तन्यम् मन्ये धरणिधरकन्ये हृदयतः पयः पारावारः परिवहति सारस्वतमिव दयावत्या दत्तम् द्रविडशिशुरास्वाद्य तव यत् कवीनाम् प्रौढानाम् अजनिकमनीयः कवयिता हरक्रोधज्वालावलिभिरवलीढेन वपुषा गभीरे तेनाभि सरसि कृतसङ्गो मनसिजः समुत्तस्थौ तस्मात् अचलतनये धूमलतिका जनस्ताम् जानीते तव जननि रोमावलिरिति यदेतत्कालिन्दे तनुतरतरङ्गाकृति शिवे कृशे मध्ये किञ्चित् जननि तव तद्भाति सुधियाम् विमर्दादन्योन्यम् कुचकलशयोरन्तरगतम् तनूभूतम् व्योम प्रविशदिव नाभिम् कुहरिणीम् स्थिरो गङ्गावर्तः स्तनमुकुलरोमावलिलता कलावालम् कुण्डम् कुसुमशरतेजोहुतभुजः रतेर्लीलागारम् किमपि तव नाभिर्गिरिसुते बिलद्वारम् सिद्धेः गिरिशनयनानाम् विजयते निसर्गक्षीणस्य स्तनतटभरेण क्लमजुषो नमन्मूर्तेर्नारी तिलकशनकैस्तृट्यत इव चिरन्ते मध्यस्य त्रुटिततटिनीतीरतरुणा समावस्थास्थेम्ना भवतु कुशलम् शैलतनये कुचौ सद्यस्विद्यत्तटघटितकूर्पासभिदुरौ कषन्तौ दोर्मूले कनककलशाभौ कलयता तव त्रातुम् भङ्गात् अलमिति वलग्नम् तनुभुवा त्रिधानद्धम् देवि त्रिवलिलवली वल्लिभिरिव गुरुत्वम् विस्तारम् क्षितिधरपतिः पार्वति निजात् नितम्बादाच्छिद्य त्वयि हरणरूपेण निदधे अतस्ते विस्तीर्ण गुरुरयमशेषाम् वसुमतीम् नितम्बप्राग्भारः स्थगयति लघुत्वम् नयति च करीन्द्राणाम् शुण्डान् कनककदलीकाण्डपटलीम् उभाभ्यामूरुभ्याम् उभयमपि निर्जित्य भवति सुवृत्ताभ्याम् पत्युः प्रणति कठिनाभ्याम् गिरिसुते विधिज्ञे जानुभ्याम् विबुधकरिकुम्भद्वयमसि पराजेतुम् रुद्रम् द्विगुणशरगर्भौ गिरिसुते निषङ्गौ जङ्घेते विषमविशिखो बाढमकृत यदग्रे दृश्यन्ते दशशरफलाः पादयुगली नखाग्रच्छद्मानः सुरमकुटशाणैकनिशिताः श्रुतीनाम् मूर्धानो दधति तव यौ शेखरतया
ममाप्येतौ मातः शिरसि दयया धेहि चरणौ ययोः पाद्यम् पाथः पशुपतिजटाजोटतटिनी ययोर्लाक्षा लक्ष्मीः अरुणहरिचूडामणिरुचिः नमो वाकम् ब्रूमो नयनरमणीयाय पदयोः तवास्मै द्वन्द्वाय स्फुटरुचिरसालक्तकवते असूयत्यत्यन्तम् यदभिहननाय स्पृहयते पशूनामीशानः प्रमदवनकङ्केलितरवे मृषा कृत्वा गोत्रस्खलनमथ वैलक्ष्यनमितम् ललाटे भर्तारम् चरणकमले ताडयति ते चिरादन्तशल्यम् दहनकृतमुन्मीलितवता तुलाकोटिक्वाणैः किलिकिलितमीशानरिपुणा हिमानी हन्तव्यम् हिमगिरिनिवासैकचतुरौ निशायाम् निद्राणम् निशिचरमभागे च विशदौ वरम् लक्ष्मीपात्रम् श्रियमतिसृजन्तौ समयिनाम् सरोजम् त्वत्पादौ जननि जयतश्चित्रमिह किम् पदन्ते कीर्तीनाम् प्रपदमपदम् देवि विपदाम् कथम् नीतम् सद्भिः कठिनकमठीकर्परतुलाम् कथम् वा बाहुभ्याम् उपयमनकाले पुरभिदा यदादायन्यस्तम् दृशदिदयमानेन मनसा नखैर्नाकस्त्रीणाम् करकमलसङ्कोचशशिभिः चरूणाम् दिव्यानाम् हसत इव ते चण्डिचरणौ फलानि स्वस्थेभ्यः किसलयकराग्रेण ददताम् दरिद्रेभ्यो भद्राम् श्रियमनिशमह्नाय ददतौ ददाने दीनेभ्यः श्रियमनिशमाशानुसदृशीम् अमन्दम् सौन्दर्यप्रकरमकरन्दम् विकिरति तवास्मिन्मन्दारस्तबकसुभगे यातु चरणे निमज्जन्मज्जीवः करणचरणः षट्चरणताम् पदन्यासक्रीडा परिचयमिवारब्धुमनसः स्खलन्तस्ते खेलम् भवनकलहंसा न जहति अतस्तेषाम् शिक्षाम् सुभगमणिमञ्जीररणितच्छलादाचक्षाणम् चरणकमलम् चारुचरिते गतास्ते मञ्चत्वम् द्रुहिणहरिरुद्रेश्वरभृतः शिवस्वच्छच्छाया घटितकपटप्रच्छदपटः त्वदीयानाम् भासाम् प्रतिफलनरागारुणतया शरीरे शृङ्गारो रसैव दृशाम् दोग्धिकुतुकम् अरालाकेशेषु प्रकृतिसरला मन्दहसिते शिरीषाभाचित्ते दृशदुपलशोभाकुचतटे भृशम् तन्वी मध्ये पृथुरुरसिजारोहविषये जगत्रातुम् शम्भोः जयति करुणा काचिदरुणा कलङ्कः कस्तूरे रजनिकरबिम्बम् जलमयम् कलाभिः कर्पूरैः मरकतकरण्डम् निबिडितम् अतस्त्वद्भोगेन प्रतिदिनमिदम् रिक्तकुहरम्
विधिर्भूयो भूयो निपीडयति नूनम् तव कृते पुरारातेरन्तः पुरमसि ततस्त्वच्चरणयोः सपर्या मर्यादा तरलकरणानाम सुलभा तथा ह्येते नीताः शतमखमुखाः सिद्धिमतुलाम् तव द्वारोपान्तस्थितिभिरणिमाद्याभिरमराः कलत्रम् वैधात्रम् कति कति भजन्ते न कवयः श्रियो देव्याः को वा न भवति पतिः कैरपि धनैः महादेवम् हित्वा तव सति सतीनामचरमे कुचाभ्यामासङ्गः कुरवकतरोरप्यसुलभः गिरामाहुर्देवीम् द्रुहिणगृहिणीमागमविदो हरेः पत्नीम् पद्माम् हरसहचरीमद्रितनयाम् तुरीया कापि त्वम् दुरधिगमनिस्सेम महिमा महामाया विश्वम् भ्रमयसि परब्रह्म महिषि कदा काले मातः कथय कलितालक्तकरसम् पिबेयम् विद्यार्थी तव चरणनिर्णेजनजलम् प्रकृत्या मूकानाम् अपि च कविता कारणतया कदा धत्ते वाणी मुखकमलताम्बूलरसताम् सरस्वत्या लक्ष्म्या विधिहरिसपत्नो विहरते रतेः पातिव्रत्यम् शिथिलयति रम्येण वपुषा चिरञ्जीवन्नेव क्षपितपशुपाशव्यतिकरः परानन्दाभिख्यम् रसयति रसम् त्वद्भजनवान् प्रदीपज्वालाभिः दिवसकरनीराजनविधिः सुधासूतेश्चन्द्रोपलजललवैरर्घ्यरचना स्वकीयैरम्भोभिः सलिलनिधिसौहित्यकरणम् त्वदीयाभिर्वाग्भिः तव जननि वाचाम् स्तुतिरियम् त्वदीयाभिर्वाग्भिः तव जननि वाचाम् स्तुतिरियम् तव जननि वाचाम् स्तुतिरियम् तव जननि वाचाम् स्तुतिरियम्